श्रीबुधाष्टोत्तरशतनामस्तोत्रम्। बुधो बुधार्चितः सौम्यः सौम्यचित्तः शुभप्रदः दृढवृतो दृढफलः श्रुतिजालप्रबोधकः सत्यवासः सत्यवचः श्रेयसां पतिरव्ययः सोमजः सुखदः श्रीमान् सोमवंशप्रदीपकः वेदविद्वेदतत्त्वज्ञो वेदान्तज्ञानभास्वरः विद्याविचक्षण विभुर्विद्वत्प्रीतिकरोर्जः विश्वानुकूलसञ्चारो विशेषविनयान्वितः विविधागमसारज्ञो वीर्यवान् विगतज्वरः त्रिवर्गफलदोऽनन्तः त्रिदिशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञो बलिबन्धविमोचकः वक्रातिवक्रगमानो वासवो वसुधाधिपः प्रसन्नवदनो वन्द्यो वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धुः सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यो वाताङ्गो वातरोगः स्थूलस्थैर्यगुणाध्यक्षः स्थूलसूक्ष्मादिकारणः अप्रकाशः प्रकाशात्मा खलो गगनभूषणः विधिस्तुत्यो विशालाक्षो विद्वज्जनमानोहरः चारुशीलस्वप्रकाशः चपलश्च जितेन्द्रियः उदन्मुखो मखासक्तो मगधाधिपतिर्हरः सौम्यवत्सरसञ्जातः सोमप्रियकरः सुखी सिंहाधिरूढः सर्वज्ञः शिखिवर्णः शिवङ्करः पीताम्बरोत्पीतवपुः पीतच्छत्रध्वजाङ्कितः खड्गचर्मधरः कार्यकर्ता कलुषहारकः आत्रेयगोत्रजोऽत्यन्तविनयो विश्वपावनः चाम्पेयपुष्पसङ्काशः चारणः चारुभूषणः वीतरागो वीतभयो विशुद्धकनकप्रभः बन्धुप्रियो बन्धमुक्तो बाणमण्डलसंश्रितः अर्केशानप्रदेशस्थः तरकास्त्रविशारदः प्रशान्तः प्रीतिसंयुक्तः प्रियकृत् प्रियभाषणः मेधावी माधवासक्तो मिथुनाधिपतिः सुखी कन्याराशिप्रियः कामप्रदो घनफलाश्रयः बुधो बुधार्चितः सौम्यः सौम्यचित्तः शुभप्रदः दृढवृतो दृढफलः श्रुतिजालप्रबोधकः सत्यवासः सत्यवचः श्रेयसां पतिरव्ययः सोमजः सुखदः श्रीमान् सोमवंशप्रदीपकः वेदविद्वेदतत्त्वज्ञो वेदान्तज्ञानभास्वरः विद्याविचक्षण विभुर्विद्वत्प्रीतिकरोर्जः विश्वानुकूलसञ्चारो विशेषविनयान्वितः विविधागमसारज्ञो वीर्यवान् विगतज्वरः त्रिवर्गफलदोऽनन्तः त्रिदिशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञो बलिबन्धविमोचकः वक्रातिवक्रगमानो वासवो वसुधाधिपः प्रसन्नवदनो वन्द्यो वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धुः सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यो वाताङ्गो वातरोगः स्थूलस्थैर्यगुणाध्यक्षः स्थूलसूक्ष्मादिकारणः अप्रकाशः प्रकाशात्मा खलो गगनभूषणः विधिस्तुत्यो विशालाक्षो विद्वज्जनमानोहरः चारुशीलस्वप्रकाशः चपलश्च जितेन्द्रियः उदन्मुखो मखासक्तो मगधाधिपतिर्हरः सौम्यवत्सरसञ्जातः सोमप्रियकरः सुखी सिंहाधिरूढः सर्वज्ञः शिखिवर्णः शिवङ्करः पीताम्बरोत्पीतवपुः पीतच्छत्रध्वजाङ्कितः खड्गचर्मधरः
कार्यकर्ता कलुषहारकः आत्रेय गोत्रजोऽत्यन्त विनयो विश्वपावनः चाम्पेय पुष्प संकाशः चारणः चारुभूषणः वीतरागो वीतभयो विशुद्ध कनक प्रभः बन्धुप्रियो बन्धमुक्तो बाणमण्डल संश्रितः अर्केशान प्रदेशस्थः तरकास्त्र विशारदः प्रशान्तः प्रीति संयुक्तः प्रियकृत् प्रियभाषणः मेधावी माधवासक्तो मिथुनाधिपति सुखी कन्या राशि प्रियः कामप्रदो घनफलाश्रयः बुधो बुधार्चितः सौम्यः सौम्यचित्तः शुभप्रदः दृढवृतो दृढफलः श्रुतिजालप्रबोधकः सत्यवासः सत्यवचः श्रेयसां पतिरव्ययः सोमजः सुखदः श्रीमान् सोमवंशप्रदीपकः वेदविद्वेद तत्त्वज्ञो वेदान्तज्ञानभास्वरः विद्याविचक्षण विभुर्विद्वत्प्रीतिकरोर्जः विश्वानुकूल संचारो विशेष विनयान्वितः विविधागमसारज्ञो वीर्यवान् विगतज्वरः त्रिवर्गफलदोऽनन्तः त्रिदिशाधिपपूजितः बुद्धिमान् बहुशास्त्रज्ञो बलिबन्धविमोचकः वक्रातिवक्रगमानो वासवो वसुधाधिपः प्रसन्नवदनो वन्द्यो वरेण्यो वाग्विलक्षणः सत्यवान् सत्यसङ्कल्पः सत्यबन्धुः सदादरः सर्वरोगप्रशमनः सर्वमृत्युनिवारकः वाणिज्यनिपुणो वश्यो वाताङ्गो वातरोगः स्थूलस्थैर्यगुणाध्यक्ष स्थूलसूक्ष्मादिकारणः अप्रकाशः प्रकाशात्मा घनो गगनभूषणः विधिस्तुत्यो विशालाक्षो विद्वज्जनमानोहरः चारुशीलः स्वप्रकाशः चपलश्च जितेन्द्रियः उदन्मुखो मखासक्तो मगधाधिपतिर्हरः सौम्यवत्सर सञ्जातः सोमप्रियकरः सुखी सिंहाधिरूढः सर्वज्ञः शिखिवर्णः शिवङ्करः पीताम्बरो पीतवपु पीतच्छत्रध्वजाङ्कितः खड्गचर्मधरः कार्यकर्ता कलुषहारकः आत्रेय गोत्रजोऽत्यन्त विनयो विश्वपावनः चाम्पेय पुष्प संकाशः चारणः चारुभूषणः वीतरागो वीतभयो विशुद्ध कनक प्रभः बन्धुप्रियो बन्धमुक्तो बाणमण्डल संश्रितः अर्केशान प्रदेशस्थः तरकास्त्र विशारदः प्रशान्तः प्रीति संयुक्तः प्रियकृत् प्रियभाषणः मेधावी माधवासक्तो मिथुनाधिपति सुखी कन्या राशि प्रियः कामप्रदो घनफलाश्रयः बुधस्य एवं प्रकारेण नाम्नामष्टोत्तरं शतं सम्पूज्य विधिवत् कर्ता सर्वान् कामान् वाप्नुयात्। इति श्री बुध अष्टोत्तरशतनाम स्तोत्रम्।